जितेन्द्रसिंहः। उपवेशने अनुसंधान नवाचारादि विषयेषु भवेत् चर्चा। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य तंजानिया देशस्य 4 दिवसीय यात्रायै प्रस्थास्यति। जयशंकरः स्वसमकक्षीयेण सह 10 भारत तंजानिया संयुक्तायोगस्य उपवेशनस्य करिष्यति सहाध्यक्षताम्। देशयोः मिथः द्विपक्षीय सम्बन्धान् दृढीकर्तुं भविष्यति बलम्। फिलिस्तीन राष्ट्रस्य जेनिन स्थाने सर्वबृहत् सैन्याभियानेषु अन्यतमं समाप्य इस्राएल सेनया प्रत्यागमनम् आरब्धम्। जेनिन इत्यत्र कृते ड्रोन इति नभो यन्त्रीये आक्रमणे 12 जनाः मृताः आसन्। भारतीय पदकन्दुकदलेन जितं सेफ चैंपियनशिप इति कीर्तिमानम्। रोमाञ्चके अन्त्यद्वन्द्वे कुवैतदलं पेनल्टी शूटआउट इत्यस्मिन् 5-4 इति गोलाङ्कैः पराजितम्। सततं द्वितीयम् अथ च आहत्य 9 वारं भारतेन सेफ चैंपियनशिप कीर्तिमानम् अर्जितम्। पूर्व भारतीयः कुशलः कन्दुकक्षेपकः अजीत आगरकरः संवृत्तः भारतीय क्रिकेट दलस्य मुख्य चयनकर्ता चेतन शर्मणः स्थानं स्वीकरिष्यति। अजीत आगरकरः देशस्य अन्यतमेषु क्रीडकेषु अस्ति। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। महाराष्ट्रस्य राजनीतिः साम्प्रतं संघर्षं सम्मुखीकरोति। एनसीपी इति दलस्य समूहद्वयेनापि अद्य उपवेशनम् आकारितमस्ति। राष्ट्रिय कांग्रेस पार्टी इति दलस्य राष्ट्रियः अध्यक्षः शरद पवारः मध्याह्ने 1:01 उपवेशनस्य आकारणं कृतवान् अस्ति। तत्रैव सत्तारूढेन एकनाथ शिंदे देवेन्द्र फडणवीस प्रशासनेन सह संयुतिरतस्य अजीत पवार समूहस्य मन्त्रणा 11:00 भविष्यति। समूहद्वयेन अपि सम्मेलनम् उद्दिश्य नीतिनिर्देशाः प्रकाशिताः सन्ति। अजीत पवारस्य दलेन सह विरोधानन्तरम् आचरितं राजनीतिकसंघर्षम् अवलम्ब्य गतदिने अपि मन्त्रणा आयोजिता। कांग्रेस शिवसेनयोः नेतारः एनसीपी इति दलस्य अध्यक्षेण शरद पवारेण सह सम्मिल्य तं प्रति स्वीयं समर्थनं प्रकटितवन्तः। अत्रान्तरे एव उपमुख्यमन्त्री अजित पवारः अथ एनसीपी इति दलस्य तदीयसहयोगिनः मन्त्रिपदस्य शपथग्रहणानन्तरं गतदिने प्रथमं तावत् मन्त्रिमण्डलीयोपवेशने सम्मिलिताः अभवन्। ततः अजित पवारः उक्तवान् यत् विभागानां विभाजननिर्णयं मुख्यमन्त्री एकनाथ शिंदेः ग्रहीष्यति। उपमुख्यमन्त्री अजित पवारः मुम्बई महानगरे दलस्य नवं कार्यालयम् अपि उद्घाटितवान्। एनसीपी इत्यस्य दलस्य नवे कार्यालये अजित पवारः सुनील तटकरे इत्येतस्मै महाराष्ट्रस्य एनसीपी इति दलस्य अध्यक्षपदभारं प्रदत्तवान्। अवधेयं यत् अजित पवारः स्वीय कार्यालये एनसीपी इति दलप्रमुखस्य शरद पवारस्य छायाचित्रमपि स्थापितवान् अस्ति। अत्र विषये शरद पवारः उक्तवान् यत् अहं यस्य दलस्य राष्ट्रियः अध्यक्षः अस्मि, जयन्तः पाटिलः च प्रदेशाध्यक्षः अस्ति, केवलं तद्दलमेव मदीयं छायाचित्रं प्रयोक्तुं शक्नोति। शरद पवारः अद्य सायं दिल्लीं प्रति प्रस्थास्यति। जुलाई मासस्य 6 दिनाङ्के दिल्ल्यां दलस्य कार्यकारिण्याः उपवेशनं सुनिश्चितमस्ति। मुम्बई महानगरे G20 समूहस्य अनुसंधान नवाचार प्रयास शिखर सम्मेलनम् अथ अनुसंधान मन्त्रिणाम् उपवेशनं प्रचलति। केन्द्रीय विज्ञान प्रौद्योगिकी राज्यमन्त्री जितेन्द्र सिंहः अद्य G20 अनुसंधान मन्त्रिणाम् उपवेशनस्य अध्यक्षतां करिष्यति। सम्मेलने G20 सदस्य देशानां 39 अनुसंधान मन्त्रिणः, आमन्त्रित देशानां प्रतिनिधयः अथ अन्ताराष्ट्रिय संघटनानाम् आहत्य 7000 प्रतिनिधयः सम्मिलिताः भवन्ति। सम्मेलने G20 विज्ञान सहभागिता संबद्धे मन्त्रिस्तरीय घोषणापत्रे विचारः विधीयमानः अस्ति।
राष्ट्रपतिपदासीना द्रौपदी मुर्मु महाराष्ट्रस्य यात्रावधौ गढ़चिरौली स्थलस्य गोंडवाना विश्वविद्यालयस्य 10मे दीक्षान्तसमारोहे सम्मिलिता भविष्यति। अत्रान्तरे विभिन्नासु शैक्षणिकशाखासु स्वर्णपदकविजेतृभ्यः 6 छात्रेभ्यः राष्ट्रपतिः सम्माननं प्रदास्यति। मध्याह्ने राष्ट्रपतिः नागपुरस्य कोराडी स्थले भारतीय विद्याभवनस्य सांस्कृतिककेन्द्रम् उद्घाटयिष्यति। एतस्य केन्द्रस्य प्रथमे तले सचित्रं रामायणस्य आकर्षकं प्रदर्शनं कृतमस्ति। तावत् द्वितीये तले स्वतन्त्रतासेनानीनां वीरताकथाः सचित्रं प्रदर्शिताः सन्ति। प्रधानमंत्री महाराष्ट्रस्य धुले स्थले संजातं दुर्घटनाक्रममालक्ष्य दुःखं व्यक्तवान्। सः ट्वीट सन्देशे लिखितवान् यत् महाराष्ट्रस्य धुले नगरे दुरापन्ना दुर्घटना दुःखावहा अस्ति। शोकसन्तप्तपरिवारान् प्रति मदीयाः संवेदनाः। व्रणितानां शीघ्रस्वास्थ्यलाभार्थं प्रार्थये। मृतकाणां परिजनेभ्यः PMNRF इत्येतस्मात् कोषतः 2 लाख रूप्यकाणाम् अनुग्रहराशिः प्रदास्यते। व्रणितेभ्यः च 50,000 रूप्यकाणि प्रदास्यन्ते। विदेशमन्त्री एस जयशंकरः 3 दिनात्मकीं यात्रामुद्दिश्य अद्य तंजानिया देशं गच्छति। यात्रायाः प्रथमे चरणे डॉक्टर जयशंकरः अद्य ज़ंज़ीबार स्थलं प्राप्स्यति। दिनद्वयं यावत् च तत्र निवासकाले जयशंकरः भारतप्रशासनद्वारा वित्तपोषितजलापूर्तिपरियोजनायाः निरीक्षणं करिष्यति। विदेशमन्त्री तंजानिया देशं प्राप्तस्य भारतीय नौसेनापोतस्य त्रिशूलस्य स्वागतसमारोहे अपि सहभागितां करिष्यति। अनन्तरं विदेशमन्त्री 7 दिनाङ्कतः 8 दिनाङ्कं यावत् तंजानियायाः दार ए सलाम इत्येतस्मिन् नगरे निवासं करिष्यति, यत्र स्वीयसमकक्षेण समं 10मे भारत तंजानिया संयुक्तायोगस्य उपवेशने सहाध्यक्षतां करिष्यति। दार ए सलाम नगरे विदेशमन्त्री मंत्रिमण्डलस्तरीय मन्त्रिभिः अथ देशस्य शीर्षनेतृत्वैः समं मेलनं समाचरिष्यति। विदेशमन्त्री स्वीय यात्रावधौ भारतस्य संसदीय मैत्री समूहस्य सदस्यान् अपि मेलिष्यति। भारत तंजानिया व्यापारोपवेशनस्य उद्घाटनेन सहैव सः प्रवासी भारतीयान् अपि सम्बोधयिष्यति। दार ए सलाम इत्यस्मिन् नगरे स्थापितस्य स्वामी विवेकानन्दस्य प्रतिमायाः तत्र अनावरणमपि करिष्यति। राष्ट्रीय स्वयंसेवक संघस्य संघचालकः डॉक्टर मोहनराव भागवतः मंगलवासरे प्रधानमंत्री नरेंद्र मोदिना राजाभाऊ नेने द्वारा च गुजराती भाषायां लिखितस्य सेतुबन्ध इत्यस्य पुस्तकस्य मराठी संस्करणं लोकार्पितवान्। कार्यक्रमस्य आयोजनं मुम्बई महानगरे अभवत्। सरसंघचालकः डॉक्टर मोहनराव भागवतः कार्यक्रमं सम्बोधयन् उक्तवान् यत् संघपद्धत्यां मार्गदर्शनं भाषणेन न अपितु अनुभवेन भवति। लक्ष्मणरावः ऋषिः एव आसीत्। तेन प्रदर्शितः मार्गः अनुकरणीयः अस्ति। संघः कथमपि हिंसां न मनुते। आपत्काले अपि संघस्वयंसेवकैः शान्तिसंयमपुरस्सरं विरोधः कृतः आसीत्। अथ लक्ष्मणराववर्यः एतस्य उदाहरणमस्ति। एतस्मिन् कार्यक्रमे मुख्य अतिथिः रूपेण उत्तरप्रदेशस्य पूर्वराज्यपालः रामनाईकवर्यः, विशेषातिथिरूपेण च स्वयंसेवकः विमल केडियाः समुपस्थितः। फिलिस्तीन देशस्य वेस्ट बैंक इत्येतस्य पश्चिमतटस्य जेनिन नगरात् इस्राएल सैनिकानां प्रत्यावर्तनं समारब्धम्। एकं रक्षासूत्रानुसारं वर्षेभ्यः नियन्त्रणाधीने वेस्ट बैंक इत्यत्र तटे बृहत्तमेषु सैन्याभियानेषु एकतमं सैन्याभियानं सम्पाद्य इस्राएल देशस्य सेना मंगलवासरे फिलिस्तीन नगरस्य जेनिन स्थलात् अपसरणम् आरब्धवती। अवधेयं यत् सोमवासरे इस्राएल देशस्य सेना फिलिस्तीन नगरस्य जेनिन स्थले ड्रोनाक्रमणं कृतवती। फिलिस्तीन अधिकारिणः उक्तवन्तः यत् जेनिन स्थलस्थे आक्रमणे न्यूनातिन्यूनं 12 जनाः मृताः जाताः। भारतस्य पूर्वः कुशलः कन्दुकक्षेपकः अजीतः आगरकरः भारतीय क्रिकेट मण्डलस्य चयनसमितेः
अध्यक्षत्वेन नियुक्तः जातः। अशोक मल्होत्रायाः अध्यक्षतायुताया क्रिकेट परामर्शक समित्या समं संजातं साक्षात्कारानन्तरम् आगरकरः पुरुषदलीय वरिष्ठ चयन समितेः अध्यक्षः नियुक्तिं गतः। भवद्भिः अवश्यं ज्ञेयं यत् आगरकरः 26 निकषस्पर्धाः, 24/20 अन्ताराष्ट्रियस्पर्धाः, 91 एकदिवसीयस्पर्धाः च खेलितवान्। एकदिवसीयस्पर्धासु त्रिधा विश्वचषकविजेत्री भारतीयदले अपि सः सहभागित्वेन आसीत्। प्रशान्तमहासागरीये नभक्षेत्रे रूसदेशस्य मिग-31 इति योद्धृविमानं प्रशिक्षणाभियानस्य अवधौ दुर्घटनाग्रस्तं जातम्। योद्धृविमाने आरूढयोः चालकयोः एतावता कापि सूचना नास्ति। रक्षादलं विमानचालकयोः अन्वेषणं कुरुते। सेनया उक्तं यत् विमाने शस्त्राणि न सन्ति। अन्यविवरणम् अपि तैः न उक्तं, न च दुर्घटनायाः कारणं ज्ञापितम्। भारतीयपदकन्दुकदलेन सेफ चैंपियनशिप इति विजेत्य कीर्तिमानं स्थापितम्। स्पर्धायाः रोमाञ्चके अन्त्यचक्रे कुवैतदलं पेनल्टी शूटआउट इत्यस्मिन् 5-4 इति गोलाङ्कैः पराजितम्। इत्थं सततं द्वितीयम् अथ च आहत्य 9 वारं भारतेन सेफ चैंपियनशिप कीर्तिमानमर्जितम् अस्ति। श्रावणमासस्य प्रथमे दिने हरिद्वारनगरी भगवतः शम्भोः जयोद्घोषैः अभिगुञ्जिता। 12 दिवसीयाय कांवड इति पवित्रमेलकाय यात्रा आरब्धा अस्ति। गंगाजलं स्वीकर्तुं कांवडयात्रिणः हरिद्वारं प्राप्नुवन्तः सन्ति। आरम्भिके प्रथमे सप्ताहे पदकांवडयात्रा भविष्यति, अथ च जुलाई मासस्य 10 दिनाङ्कस्य अनन्तरं डाक कावड यात्रा प्रारप्स्यते। डाक कावड यात्रायां वाहनैः कावडयात्रिणः विशिष्टानि कावड इति पवित्रपात्राणि स्वीकृत्य गंगाजलम् आनेतुं हरिद्वारं प्राप्नुवन्ति। कावडयात्रिणां परिचयपत्रं तत्र अनिवार्यं कृतमस्ति। 12 फीट इत्यतः उन्नतं कावड इति पवित्रपात्रं नेतुं प्रतिबन्धः कृतः अस्ति। कावडयात्रायै पर्याप्तसज्जताः तत्र कृताः सन्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।